ओम श्री गुरुभ्यो नमः। हरि ओम। गणनाहं त्वा गणपतिं भवामहे कविं कवीनामुपश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्वन्नुन्नोतिभिश्रीसादनम्। ओम श्री महागणपतये नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः तेरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवैदं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नत्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांतिः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवैदं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नत्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसंस्करद्धिया वायुवस्वा रश्मिपतयः मरीच्यात्मनो अध्रुवः देवीर्भुवनसुवरीः पुत्रवत्वायमे सदा महानाम्नीर्महामानाः महसोमसस्वः देवीर्पर्जन्यसुवरीः पुत्रवत्वायमे सदा अपाशश्मिमपारक्षः अपाशश्मिमपारगम् अपाः ग्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवीरजिदागिष्टा भुवनं देवसुवरीः आदित्यानतिथिं देवीं योनिनोद्यमुदीशिता शिवा नश्यन्तमा भवन्तु दिव्या आपोषदयः स्मृतिका सरस्वती मा देव्यां सन्दृशे प्रतिप्रत्यक्षमैदिह्यम् अनुमानचतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विदाः स्यते सूर्यो मरीचिमा तत्ते सर्वत्महाद्गुणा ददी तस्याः पाकविशेषेण कृतङ्कालविशेषणं नदीवप्रभवात् काचिते अक्षय्याः सन्ध्यते यदा तान्नद्योभिः समायन्ति सौरुसती न निवर्तते एवं नानासमुत्थानाः कालासंवत्सरगृषिदाः अनुजश्च मासश्च सर्वे समयन्द्रितं सदैः सर्वैः समाविष्टः ऊरुसन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अनुविष्टमहत्पिश्च समारूढप्रतिष्ठते संवत्सरप्रत्यक्षेण नाधिसत्त्वप्रतिष्ठते पठरो विग्लितपिङ्गः एतद्वर्णलक्षणं यत्रैतदुपदिश्यते सहसं तत्र नीयते एकगुं शिरोणा नामके कृत्स्नं तद्लक्षणम् उभयतत्सप्तेहेन्द्रियाणि जल्पितं त्वे वदिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रं ते अन्यते विश्वरूपे हनि जौरिवासी विश्वाहि माया आवलिस्वधावः भद्राते पूषन्निहरातिरस्वती नात्रबोनं न पूषा न पशवः नादित्यः संवत्सरे प्रत्यक्षेण प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमं रूपं योऽस्य महानर्थ उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति समाहरणं दद्यात् सा कञ्चानागं सत्ततमाहुरेकजं षडुद्यमाऋषयो देवजा इति तेषामिष्टानि विधानि दामशः तात्रे रेजन्ति विकृतानि रूपशः को नु मर्यामि ततः सका सकायमब्रवीत् जः को अस्मदीशते यस्तीत्यादि सखविदुकं सकायं तस्य वाचपि भागो अस्ति यदि गुं शृणोत्यलघुं शृणोति न हि प्रवेद सुकृतस्य पन्तामिति ऋतुर्ऋतुना मृज्यमानः विनादाभिजावः षष्टिश्चिगं सखावल्काः शुक्लकृष्णौ च साष्टिकौ सारागवस्त्रै जलदक्षः वसन्तो वसुभिः सह संवत्सरत् सवितुः वैशप्रथमस्मृतः अमोधा नादयते धन्यान् अमोघिश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदिश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनाहान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेण वर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषाः प्रतिक्येन सह विश्वरूपाणि वा सागुंसि आदित्यानाः निबोधत संवत्सरीणं कर्मफलं वर्षाभिर्ददागुंसः अदुःखोदुःखचक्षुरिव तद्मापि तैव दृश्यते शीतेनाहं व्यतेन्निव ऋतुदक्ष इव दृश्यते ह्लादे देहे जलदश्चैव सामितच्च चक्षुषि या विप्रजा प्रगृह्यन्ते संवत्सराता प्रगृह्यन्ते या प्रतिष्ठन्ति संवत्सरे ता प्रतिष्ठन्ति वर्षाभ्यैस्ततः अक्षिदुःखोदितश्चैव विप्रसन्ने कनीनके आङ्क्ते जागरणं नास्ति ऋभूनाहन्तन्निबोधत कनकावानि वा सागुंसि आतानिबोधत अन्नमस्मीतमरिज्मीत अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदिश्यते अभितोन्मन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखविव सन्नद्धा सहजशेः अपद्वस्तैर्वस्तिवर्णैरिव ऋषिकाशक्कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्यैव लोगिनी एव चक्षुषी विद्यात् अक्ष्णयोः क्षिपणोरिव दुर्भिच्छन्देव लोकेषु मनुनामुतकं गृहे एतावाच प्रवदन्तीः वैदितो यान्ति शैशिरीः
ताग्निः पवान अन्वयीषत इह जीविकामपरिपश्यन् तस्यै च भवति इहेवस्वतपसः मरुतसूर्यत्वचः कर्मजप्रदा आवृणे अतिताम्राणि वासागुंसि अष्टिवज्रिशदग्नि च विश्वदेवा विप्रहरन्ति अग्निजिह्वाचश्चद नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्चन विद्यते दिव्यशेखाधनुनाग्निः पृथिव्यामुपराशिता तस्येन्द्रो वम्रिरूपेण धनुर्जामत्सिनः स्वयं ततीन्द्रधनुरित्यज्यम् अब्रवर्ग्ने शक्षते एतदैव जिज्ञोर्बारहस्पत्यस्य एतद्रुद्रस्तधनुः रुद्रसत्त्वेव धनुराग्निः किर उत्पिपेश सप्रवर्ग्यो भवत् तस्माद्य सप्रवर्ग्येण यज्ञेन एतते रुद्रसशिरप्रतिदाति नैनकं रुद्र आरुको भवति एवं वेद अत्यूर्ध्वा चोतिरश्चात् शिशिरप्रतिष्ठते नैव रूपन्नमासागुंसि न चक्षुप्रतिष्ठते अन्योन्यन्तु नैग्स्रातः सतस्तत्तेव लक्षणं लोहितोक्षिचारशीष्णिः सूर्यस्योदयं प्रति त्वं करोषि न्यञ्जलिकां त्वं करोषि निजानुकां मेहेन्यञ्जलिका अमिवाचमुपासनामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मणाप्नोति एवं वेद सकुलसंवत्सर एतैः सेनानिभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैष भवति अवद्रप्सो अगुं सुमतीमतिष्ठते ज्ञानकृष्णो दशभिः सहस्रैः आवर्तमिन्द्रसच्चादमन्तम् उपश्नुहितन्द्रुमणामतद्रामिति एतैवेन्द्रसलाविर्क्या सह असुरान् परिविष्टति पृथिव्यागुं सुमति तामन्वपति सत्संवत्सरो दिवञ्च नैवं विदुषाचार्याहन्ते वासिनो अन्योन्यस्मै दृह्यातां यो दृक्ष्यति व्रजते स्वर्गान् लोकात् इत्युमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वंसनिर्वचनाः आरोहो व्राजः पटरः पतङ्गः सन्नो ज्योतिषीवान् विभासः ते अस्मै सर्वे दिवमादवन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोष्टमः तमहामेरुन्न जहाति तस्यैष भवति नित्ये शिल्पन् कश्यपरोचनावत् इन्द्रियावत् पुष्कलं चित्रबाणु यस्मिन् सूर्यार्पिता सप्तसागं तस्मिन् राजानमधिविश्र एवमिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमकश्यपादधिर्नमति मृताकर्मकृतिवैवं प्राणो जीवानि इन्द्रजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमामेतान् सप्तसूर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्ण च प्लाक्षिः आनुश्रविक एव नो कश्यप इति युभो वेदहिते नैषेकमिव महमेरं गन्तुम् अपश्यमामेतत्सूर्यमण्डलं परिवर्तमानं गार्यः प्राणत्रातः गच्छन्त महामेरुम् एकञ्च जगदं राजपटरपतङ्गा निहने तिष्ठन्नादवन्ति तस्मादिह तत्पृतभाः अमुत्रेतरे तस्मादिह तत्पृतभाः तेषामेष भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेदिपतिवृत्तक्षिणावान् ते अस्मै सर्वे दमादवन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तद्विजर्सूर्या इत्याचार्याः तेषामेष भवति सप्तदिशो नाना सूर्याः सप्तहोतारऋत्विजः देवा आदित्याय सप्त तेभिः सोमाभिरक्षण इति तदभ्यां न्यायः दिग्भ्राजऋतोः करोति एतैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैष भवति यद्याव इन्द्रते शतं भूमिः उत स्युः नत्वा वज्रेण सहस्रकं सूर्याः अनुनजातमष्टरोदशी इति नानालिङ्गत्वान्दृतोन्नाना सूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात् ऊर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादिनीकं चक्षुर्मित्रस्वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगदस्तत्सुषश्चेति क्वेदमब्रन्निविशते क्वायगुं संवत्सरो मितः क्वः क्वेयं देवरात्रि क्वमासा ऋतवश्रुताः अर्धमासा मुहूर्ताः निमेषाषुडिभिः सह क्वेमा आपो निविशन्ते इति तो यान्ति सम्प्रति कालाप्सु निविशन्ते आपस्सूर्ये समाहिताः अब्राहाण्यपप्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि यञ्चासौ सरोदसी किग्गिस्विदन्तरान्तराभूतं येने मे वृतते उभे विष्णुना वृतते भूमि इति वत्सस्य वेदना इरावती जीनुमतिः भूतं सूयवसनी मनुषेदसस्येः व्यष्टभ्ना द्रोदसी विष्णवेते दादर्तपृथिवीमपितो मयूकैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः यजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराः दीप्तिरुच्यते त्रिपथाद्धारयद्देवः
यद्विष्णोरेकमुत्तमम् अग्निये वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अहं मध्यमं च तं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति अहमाहुः परं मृत्युं मममानं तु मध्यमम् अग्निरेवामुमो मृत्युः चन्द्रमाः शत्रुश्चते अनाभोगाः परं मृत्युं पापान् संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यमायन्ति शतमुग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्न सद्ब्रह्मन् प्रब्रूहि यदि वेहेस्ता शतो गृहान् कश्यपादुदिता सूर्याः पापाग्निघ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र नश्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपाहान्यपातकेशासः तत्र ते यो निजाजनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमाना स्वकर्मभिः आशातिका कृमैव तपूयन्ते वासवैः अपैतुं मृत्युञ्जयति एवं वेद सकलुवैवं विद्ब्राह्मणः दीर्घश्रुतमो भवति कश्यपस्यातिथि सिद्धागमनः कस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुगः ऋषिर्ह दीर्घश्रुतमः निन्द्रस्य कर्मो अतिथिरिति कश्चित् पश्चको भवति यत्सर्वं परिपक्षयति इति सौक्ष्म्यात् अतग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुपताराय अस्मान् विश्वान् देववयुनानि विद्वान् युह्योद्यस्मज्जुहुरानमेह मेनः भूयिष्ठान्तेन मुक्तिं विधेमेति अग्निश्च दातवेदाश्च सहोजाजिरः प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विदर्पेवाष्टमोऽग्नीनाम् एतेष्टौ वसवक्षिता इति एतत्त्वेवाग्नेरक्षिर्वर्णविशेषाः नीलार्षि च पीतकाः शिष्येति अथ वायोरेकादशपुरुषस्यैकादश स्त्रीकस्य प्रभ्राजमाना व्यवधाताः याश्चवासिकवैदिताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैदित इत्येकादश नैनं वैदितो हि नस्ति एवं वेद सहोवाच व्यासपाराशर्यः विद्युद्वदमेवाहुं मृत्युमयि च मितै तत्त्वकामहुं हन्ति एवं वेद अथ गन्धर्वगणाः स्वानभ्राट् अङ्गारिबम्बारिः हस्तस्सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवर्चाः कृतिरित्येकादश गन्धर्वगणाः देवाश महादेवाः तस्मयश्च देवागरगिरः नैनं गरो हि नस्ति एवं वेद गौरी विमाय सलिलानि तक्षति एकपति द्विपति सा चतुष्पति अष्टापति नवपति बभूषीः सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अथ निगतव्याख्याताः तान् अनुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसौदूपयः स्वापयो गृहमेधाः श्येत्येते ये चेमेशिमि विद्विषः पर्जन्या सप्तपृथिवीमभिवर्षन्ति वृष्टिभिरिति एतैव विभक्ति विपरीताः सप्तभिर्वातेरुदीरिताः अमूल्लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यज्ञे इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तातः ब्रह्मणा वीर्यावता शिवान् प्रतिशोदिशः संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिनस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्जन्ति गातु भेषजं सन्नो अस्तु युवतेः सञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सहस्रमितियं भूमिः परं व्योम सहस्रवित् अश्विना भुज्यूना सत्या विश्वस्य जगदस्पति जाया भूमिः पतिव्योम वितुरन्ता तुर्यतुः पुत्रो बृहस्पति रुद्रः धर्मा इति स्त्रीभुवं विक्रम वा मन्यत् जनितं वा मन्यत् विश्रूपे अहनि द्यौरिवस्तः विश्वा हि माया अवसस्वदावन्तौ भद्रावाहां पूषणाभिरातिरस्तु वासाहात्यौ चित्रौ जगतौ निदानौ द्यावा भूमिश्चरतः सगुंसकायौ तावश्विना रासभाः श्वाहं मे सुपस्पति आगतगुं सूर्यया सह त्युग्रो भुज्यमश्विनोद मेघे रगिन्न कश्चिन्मर्वा अवाहाः तमो अतुर्नौभिराः त्वन्मतिभिः अन्तरिक्षप्रुर्भिरपोदकाभिः तिस्रः शपस्थिरः तिव्रजद्भिः नासत्या भुज्युः अस्तुः पतङ्गैः समुद्रस्य धन्वन्नाद्रस्य पारे त्रिभिरतैः सदवत् विश्वरस्वैः तवितारं वितन्वन्तम् अनुभग्नातिशारम्बरः
आपपूरुषं सवितारेपसो भवत् जगुंसुतुत्तं विदित्वैव बहुसो मगिरं वशि अन्वेति जुग्रोवक्रियान्तम् आयसूयान् सोमदृप्सुषु ससङ्गामस्तमोः द्योत्योतः वाचोगाप्युपाथितत् शतगोभिस्तवाहात्येत्यन्ये रक्षसानुमिताश्रये अन्वेति परिवृत्यास्ता एवमेतौ स्तौ अश्विना ते एतेजिः पृथिव्योः आहरहर्गर्भददाते तयोरेतो वत्सावो रात्रे पृथिव्याः दिवो रात्रि ताविजुष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रे वत्सः श्वेतादित्यश्च अन्मोऽग्निः ताम्रो अरुणः ता अविजुष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रस्य वैद्युतश्च अग्नेर्वृत्तः वैद्युतस्य आदित्यस्य ताविजुष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च निहारश्च वृत्तस्योष्मा वैद्युतस्य निहारः तौ तावेव प्रतिपद्येते सेगुं रात्रि गर्भिणी पुत्रेण संवसति तस्यावादेतदुल्बणं यद्रात्रौ रश्मयः यथागोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणं प्रजया च पशुभिश्च भवति एवं वेद एदमुद्यन्तमभियन्तं चेति आदित्यपुण्यस्य वत्सः अथ पवित्रान् गिरतः पवित्रवन्तः परिवाचमासदे पितेषाहं प्रत्नो अभिरक्षति व्रतं महासमुद्रं वर्णस्थिरोददे धीरा इच्छेकुर्धरुणेश्वारभं पवित्रं ते विततं ब्रह्मणस्पतेः प्रभुर्गात्राणि पर्येषि विश्वतः अतत्तदनूर्नतधामो अश्नुते श्रितादयुद्भवन्तस्तत्समासद ब्रह्मा देवानाम् अथ सद्येतदक्षुः ऋषयः सप्तात्रिश्चयते सर्वे त्रयो अगस्तश्च नक्षत्रे संकृतो वसन् अथ सवितुष्यावा स्वस्यावर्तिकामस्य अमीये दीक्षा नीता स उच्चा नक्तन्तदृशे कुह सिद्धिवेयुः अतब्दानि वरुणस्य व्रतानि विचाकचः चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात् तत्सवितुर्वरेण्यमहे वयं देवस्य भोजनं श्रेष्ठकं सर्वदातहं सुतुरम्बकस्य धीमहि अपाहु अथ सविता त्रिवीन् सर्वान् दिवो अन्तसः नक्तन्तान्यभवन् दृशे अस्त्यस्नानं भविष्यामः नाम इव नाम मेः न पगुंसकं पुमागस्त्रस्मि स्थावरोऽस्म्यतजङ्गमः यजेयश्यष्टाहे च मया भूतानि अक्षत पशवो मम भूतानि अनुबङ्क्योऽस्मयं विभुः श्रियस्सतीः ता उमे पुंसाहुः पश्यदक्षन्वानुविचरदन्तः कवीर्यपुत्रस्य इमाचिकेत यस्ता विजानात् वितुः पिता सत् अन्धो मणिमविन्दत् तमनङ्गुलिरावयत् अग्रीवप्रत्यमुञ्चत् तमजिह्वाचस्तदा ऊर्ध्वमूलमवाच्याकं वृक्षयो वेद सम्प्रति न जातु जनसद्धद्यात् मृत्युर्मा मारयादितिः असितकं मृतितं गीतं वीणापणवलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेह विद्युदत् अतृशग्यतृश्यध्यायते अस्माज्जाता मे मितुचरन् पुत्रो निरुद्या वैदेहः अचेतायश्च चेतनः सतं मणिमविन्दते सोऽनङ्गुलिरावयत् सोऽग्रीवाः प्रत्यमुञ्चत् सोऽजिह्वासस्तदा नैतमिषं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् मितोचरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रतं तिष्ठ एकाश्वमेकयोजनम् एकचक्रमे गदुरं वादद्राजिगतं विभो नरिष्यति न व्यतते नास्याक्षो याति सज्जति यश्वेताहन् रोगितागश्चाग्नेः अते युक्त्वा तिष्ठति एकया शतशपिष्टस्वभूते द्वाभ्यामिष्टये विगुंसत्या च त्रिशुभिश्च वहसे त्रिगुंसता च नियुद्भिर्वायुविदायुमुञ्च आतनुष्वकृतनुष्व उद्दमादमसन्तम आदित्यचन्द्रवर्णानां गर्भमादेहि यः पुमान् इतस्ततकं सूर्यगतं चन्द्रमसे रसङ्कृति वारादञ्जनयाग्नेऽग्निं एको रुद्रौच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्त्रेन्द्रहरिभिः याहि मयूररोमभिः मात्वा किञ्चयमुरिण्णपाशिनः ददन्वेवता इह मामन्द्रेन्द्रहरिभिः यामि मयूररोमभिः मामागे चिन्ने मुरिण्णपाशिनः निधन्वेवता इमि अणुभिश्च महद्भिश्च निकृष्वैरसमायुतैः कालैरहरित्वमापन्नैः इन्द्रायाय सहस्रयुग अग्निर्विभ्राष्टिवतनः वायुश्वैतसिकदृकः
संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योऽगुं सुब्रह्मण्योऽगुं सुब्रह्मण्योम् इन्द्रागश्चारिवागच्च मेधादितेः मेषवर्णस्वस्य मेने गौरावस्कन्दिन्नल्यायै चार कौशिकब्राह्मणगौतमब्रुवाण अरुणाश्वाह्यागता वसवपृथिविश्वितः अष्टौ दिग्वासोऽग्नयः अग्निश्चातवेदाः चेत्येते ताम्रास्वाहा ताम्ररताः ताम्रवर्णाः सदाशिताः दण्डहस्ताः कादग्गतः इतौ रुद्राः पराङ्गताः उत्तग्स्थानं प्रमाणं च पुरोहितः बृहस्पतिश्च सविता च विश्वरूपैरिकागतां रतेनोदकवर्त्मना अप्सुषा इति तद्वयोः उत्तो वेशो वासागुंसि च कालावयमानामितप्रतीज्या वासात्या इत्यश्विनोः कोऽन्तरिक्षे सद्वं करोतीति वाशिष्ठौ रौहिणो मीमाहुंसाञ्चग्रे तस्यै च भवति वाष्टेव विद्युतति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनिमष्टपुत्राम् अष्टपत्नीं मामहीम् अहमे धनमे मृत्युः न चा मृत्युरुकावर्ते अष्टयोनिमष्टपुत्रम् अष्टपतितमन्तरिक्षम् अहमे धनमे मृत्युः न चा मृत्युरुकावर्ते अष्टयोनिमष्टपुत्राम् अष्टपत्नीं ममु दिवम् अहमे धनमे मृत्युः न चा मृत्युरुकावर्ते शुक्रामाणं मयि मुषु अतिथिर्द्यौरतिथिरन्तरिक्ष अतिथिर्जनित्वम् अष्टो अतिथिर्द्यौरतिथिरन्तरिक्षम् अतिथिर्माता च पिता च पुत्रः विश्वे देवा अतिथिपञ्चजनाः अतिथिर्जातमतिथिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जाता तन्वपरि देवा उपप्रे सप्तभिः परामार्ताण्डमास्यते सप्तभिः पुत्रैरदिति उपप्रै पूर्वयुगं पराद्यै मृत्यवेदते परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रस्य वरुणश्च याताचार्यमा च अहुंश्च भगश्च इन्द्रस्य विवस्वागचेत्येते हिरण्यगर्भो अगुंशुचिषत् ब्रह्मजज्ञानं तदपतमिति गर्भप्राजापत्यः अत पुरुषः सप्तपुरुषः यौसो तपन्युदेति स सर्वेषां भूतानां प्राणानादायोदेति मामेः प्रजायामा पशूनां माम प्राणानादायोदगाः असौव्योः स्तमेति सर्वेषां भूतानां प्राणानादायास्तमेति मामेः प्रजायामा पशूनां माम प्राणानादायास्तङ्गाः असौव्य आपूर्यति सर्वेषां भूतानां प्राणिरापूर्यति मामेः प्रजायामा पशूनां माम प्राणेरापोरिष्टाः असौव्यो प्रक्षीयति सर्वेषां भूतानां प्राणेरपक्षीयति मामेः प्रजायामा पशूनां माम प्राणेरपक्षेष्टाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणेरपप्रसन्ति चोत्सर्पन्ति च मामेः प्रजायामा पशूनां माम प्राणेरपप्रसर्पतमोत्सर्पत इमे मासाः श्राद्धमासाश्च सर्वेषां भूतानां प्राणेरपप्रसर्पन्ति चोत्सर्पन्ति च मामेः प्रजायामा पशूनां माम प्राणेरपप्रसर्पतमोत्सर्पत इमर्तवः सर्वेषां भूतानां प्राणेरपप्रसर्पन्ति चोत्सर्पन्ति च मामेः प्रजायामा पशूनां माम प्राणेरपप्रसर्पतमोत्सर्पत अयं संवत्सरः सर्वेषां भूतानां प्राणेरपप्रसर्पति चोत्सर्पति च मामेः प्रजायामा पशूनां माम प्राणेरपप्रसर्पतमोत्सर्पत इदमः सर्वेषां भूतानां प्राणेरपप्रसर्पति चोत्सर्पन्ति च मामेः प्रजायामा पशूनां माम प्राणेरपप्रसर्पतमोत्सर्पत इयगुं रात्रिः सर्वेषां भूतानां प्राणेरपप्रसर्पन्ति चोत्सर्पन्ति च मामेः प्रजायामा पशूनां माम प्राणेरपप्रसर्पतमोत्सर्पत ओं भूर्भुवस्वः एतद्वो मिथुनं मानो मृतनगुं ह्रीड्वम् अतादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्तानेष्वतेजसा बाणी रुद्राणामादित्यानागस्तानेष्वतेजसा बाणी आदित्यानामादित्यानागस्तानेष्वतेजसा बाणी सदागं सत्यानाम् आदित्यानागस्तानेष्वतेजसा बाणी अभिधून्वतामभिघ्नतां मातवतां भर्ताम् आदित्यस्य स्थानेष्वतेजसा बाणी ऋभूनामादित्यानागस्तानेष्वतेजसा वाणी विश्वेशाहं देवानाम् आदित्यानागस्तानेष्वतेजसा वाणी संवत्सरस्य सवितुः आदित्यस्य स्थानेष्वतेजसा वाणी
ओम भूर्भुवस्वः रश्मयो वो मिथुनं मानो मृतनुगुं ह्रीड्वम् आरोग्यस्य स्थानेष्वते सा वाणी व्याधिस्य स्थानेष्वते सा वाणी पटलस्य स्थानेष्वते सा वाणी पतङ्गस्य स्थानेष्वते सा वाणी स्वर्णरस्य स्थानेष्वते सा वाणी ज्योतिषीमदस्य स्थानेष्वते सा वाणी विभासस्य स्थानेष्वते सा वाणी कश्यपस्य स्थानेष्वते सा वाणी ओम भूर्भुवस्वः आपो मिथुनं मानो मृतनुगुं ह्रीड्वम् अथवायोरेकादश पुरुषस्यैकादश स्त्रीकस्य प्रभ्राजमानानागुं रुद्राणागस्थानेष्वते सा वाणी विपदादानागुं रुद्राणागस्थानेष्वते सा वाणी वाचिकवैद्युतानागुं रुद्राणागस्थानेष्वते सा वाणी रससानागुं रुद्राणागस्थानेष्वते सा वाणी पर्शानागुं रुद्राणागस्थानेष्वते सा वाणी श्यामानागं रुद्राणागस्थानेष्वते सा वाणी कपिलानागं रुद्राणागस्थानेष्वते सा वाणी अतिलो इति नागं रुद्राणागस्थानेष्वते सा वाणी ऊर्ध्वानागं रुद्राणागस्थानेष्वते सा वाणी अपपतन्तानागं रुद्राणागस्थानेष्वते सा वाणी वैद्युतानागं रुद्राणागस्थानेष्वते सा वाणी प्रभ्राजमानी नागं रुद्राणी नागस्थानेष्वते सा वाणी व्यवदादीनागं रुद्राणी नागस्थानेष्वते सा वाणी वैद्युतीनागं रुद्राणागस्थानेष्वते सा वाणी रसतानागं रुद्राणी नागस्थानेष्वते सा वाणी परुषानागं रुद्राणी नागस्थानेष्वते सा वाणी श्यामानागं रुद्राणी नागस्थानेष्वते सा वाणी कपिलानागं रुद्राणी नागस्थानेष्वते सा वाणी अतिलो इति नागं रुद्राणी नागस्थानेष्वते सा वाणी ऊर्ध्वानागं रुद्राणी नागस्थानेष्वते सा वाणी अपपतन्तीनागं रुद्राणी नागस्थानेष्वते सा वाणी वैद्युतीनागं रुद्राणी नागस्थानेष्वते सा वाणी ओम भूर्भुवस्वः रूपाणि वो मृतनं मानो मृतनुगुं ह्रीड्वम् अथाग्नेरष्टपुरुषस्य अग्ने पूर्वदिश्यस्य स्थानेष्वते सा वाणी जातवेदस उपदिश्यस्य स्थानेष्वते सा वाणी सहोजसो दक्षिणदिश्यस्य स्थानेष्वते सा वाणी अजिरा प्रभव उपदिश्यस्य स्थानेष्वते सा वाणी वैश्वानरस्य परदिश्यस्य स्थानेष्वते सा वाणी नर्यापस उपदिश्यस्य स्थानेष्वते सा वाणी पंक्तिराजस उदग्दिश्यस्य स्थानेष्वते सा वाणी विसर्पिन उपदिश्यस्य स्थानेष्वते सा वाणी ओम भूर्भुवस्वः दिशो वो मिथुनं मानो मृतनुगुं ह्रीड्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्न परिपाहि दक्षिणापरस्यां दिश्य विसर्पी नरकः तस्मान्न परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्न परिपाहि उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्न परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतकृतविद्येते इन्द्रघोषावो वसभिः पुरस्तादुपततां मनोजवसोव पृथिवीर्दक्षिणत उपततां प्रश्चेतावो रुद्रैर्पश्चादुपततां विश्वकर्माव आदित्यैरुत्तरत उपततां त्वष्टावो रूपैरुपरिष्टादुपततां संज्ञानमपश्चादिति आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणस्वलोके एवाह्येव एवाहि अग्ने एवाहि वायो एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसंस्करद्धियः वायुवश्वारश्मिपतयः मरीः चात्मानो अध्रुवः देवीर्भुवनसुवरीः पुत्रवत्वायमे सदा महानाम्निर्महामानाः महासोमसस्वः देवीर्पर्जन्यसुवरीः पुत्रवत्वाय मे सदा अपाशुष्टिमपारक्षः अपाशुष्टिमपारगम् अपाः ग्रामपचावर्जिम् अपदेवीरितोहिता वज्रं देवीरधिजागिष्ट पूर्णं देवसुवरीः आदित्यानतिथिं देवीं योनिनोद्वमुदीशत भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः तिरेरङ्गैः दृष्टवागन्तस्तनूभिः वशेम देवैदन्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नत्ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु केतवो अरुणाचश्च ऋषयो वात्तरशनाः प्रतिष्ठागुं सदाहि समाहितशोधास्तनायनं शिवा नश्यन्तमा भवन्तु दिव्या आपोषधयः स्मृतिका सरस्वती महादेव्यो सन्दृशी योपां पुष्पं वेद पुष्पवान् प्रजावाहन् पशुमान् भवति चन्द्रमा वा अपां पुष्पवान् प्रजावाहन् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति
आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अतो वै तपन्वपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्य आयतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्य आयतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य आयतनम् आयतनवान् भवति एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनोक्ता अपागुं रसयमुदगुं सन् सूर्ये शुक्रगुं समावृतम् अपागुं रसस्य रसः तमो गृह्णाम्युक्तममिति इमे वै लोका अपागुं रसः ते मुष्मिन्नादित्ये समावृताः जानदग्निमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्पदग्नं पुष्करवर्णैः पुष्करदण्डैः पुष्करैः चग्निचीर्या तस्मिन् विहायसे अग्निं प्रणीयोपसमादाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्यहञ्चीयते अतो भुवनेऽप्यनाहिता अग्निरेताः तमपि त एता अभीष्टका उपददाति अग्निहोत्रे दर्शपूर्णमातयोः वसुबन्धे चातुर्मास्येषु अतो आहुः सर्वेषु यज्ञकृतुष्विधि एतद्दस्म वा आहुःषण्डिलाः कमग्निञ्चुनुते क्षत्रियमग्निञ्चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निञ्चनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चनुते नाचिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चनुते चातुर्होत्रियमग्निञ्चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निञ्चनुते वैश्वतमग्निञ्चिन्वाणः शरीरं प्रत्यक्षेण कमग्निञ्चनुते उपानुवाक्यमाशमग्निञ्चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चनुते इममारुणकेतुकमग्निञ्चिन्वाण इति एवासौ इतश्चामुतश्चावती भाति तमिति योऽग्नेर्मितूया वेद मिथुनवान् भवति आपो वा अग्नेर्मितूयाः मिथुनवान् भवति एवं वेद आपो वा इदमासन् सलिलमेव सप्रजापतिरेकपुष्करवर्णे समभवत् तस्यान्तर्मनसि कामः समवर्तत इदगुं सृजेयमिति तस्य तस्माद्य पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनोक्ता कामस्तदग्रे समवर्ततादि मनसोरेतप्रथमे यदासीत् ततो बन्धुमसति निरविन्दन् श्रुतिप्रतीक्षा कवयो मनीषेति उपैनन्तदुपरमति यत्कामो भवति एवं वेद तदपोतप्यत तदपत्त्वा शरीरमधूनत तस्य यन्मागुं समासीत् ततो ऋणाकेतवो वातरशना ऋषय उदतिष्ठन् येन काः ते वै कानकाः ये बालाः ते बालकिल्याः यो रथः सोपाम् अन्तरतः कूर्मं भूतकं चट्पन्तं समब्रवीत् मम वै त्वन्मागुंसा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् भूत्वोतिष्ठते तमब्रवीत् त्वन्मयि पूर्वकं समभूः तमिदं पूर्वः कुरुष्वेति स इत आदायावः अञ्जलिना पुरस्तादुपाददात् एवाह्येवेति तथा आदित्य उदतिष्ठत् सा प्रतीचीदिक् अतारुणकेतुर्दक्षिणत उपाददात् एवायज्ञैति
ततो वा अग्निरुदतिष्ठते सा दक्षिणादिके अतारुणकेतुर्पश्चादुपाददात् एवा हि वायो इति ततो वायुरुदतिष्ठते सा प्रतीचीदिके अतारुणकेतुरुत्तरत उपाददात् एवा हीन्द्रेति ततो वा इन्द्र उदतिष्ठते सेयन्दिके अतारुणकेतुर्मध्य उपददात् एवा हि पूषन्निति ततो वै पूषोदतिष्ठते सेयन्दिके अतारुणकेतुरुपरिष्टादुपाददात् एवा हि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाप्सरसोदतिष्ठन् सेयन्दिके या विप्रुषो विपरापतन् ताभ्योऽसुरा रक्षागुंसि पिशाचाशोदतिष्ठन् तस्मात् ते पराभवन् विप्रभो हि ते समभवन् तदेशाभ्यनोक्ता आपो हयद्बृहतिर्गर्भमायन् दक्षं ददाना जनयन्ति स्वयंभुं तत इमेद्यसर्जन्त सर्गाः तद्भ्यो वा इदगं समभूत् तस्मादिदगं सर्वं ब्रह्म स्वयं विधि तस्मादिदगं सर्वगं शिथिलमिवा ध्रुवमिवा भवत् प्रजापतिर्वा वदत् आत्मनात्मानं विदाय तदेवानुप्रविशते तदेशाभ्यनोक्ता विदाय लोकान् विदाय भूतानि विदाय सर्वाः प्रतिशोधितश्च प्रजापतिः प्रजपदावृतश्च आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवृद्ध्य तदेवानुप्रविशति एवं वेद चतुष्टय आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्यते तनयुज्ञोर्वृष्टिः तान्येवावरुन्धे आतपतिवर्षा गृह्णाति ता पुरस्तादुपददाति एता वै ब्रह्मवर्चस्य आपः मुकुत एव ब्रह्मवर्चसमवरुन्धे तस्मान्मुकुतो ब्रह्मवर्चसितरः कूप्या गृह्णाति ता दक्षिणतो उपददाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो ददाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ता पश्चादुपददाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तिर्गृह्णाति ता उत्तरतो उपददाति ओजसा वा एतावान्तिरिवोद्गतिरिव आगूर्जतिरिव धावन्तीः ओज एवास्योः उत्तरतो ददाति तस्मादुत्तरोर्ध ओजस्वितरः संभार्या गृह्णाति ता मध्ये उपददाति यं वै संभार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपाददाति असौ वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षुपददाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाभ्यो अन्नं जायते ततवरुन्धे तं वा एतमरुणाकेतवो वातरशना ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनुक्ता केतवो अरुणासस्य ऋषयो वातरशनाः प्रतिष्ठागं सतता हि कमायितासो सहस्रधाय समिति सततश्चैव सहस्रप्रतिष्ठति एतमग्निञ्चनुते यौचैनमेवं वेद जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागं सर्वत्वाय पुष्करपर्णगं रुक्मं पुरुषमुपददाति तपो वै पुष्करवर्णं सत्यकं रुक्मः अमृतं पुरुषः एतावद्भावास्ति यावदेवास्ति तदवरुन्धे कूर्मोपददाति अपामेव मेदमवरुन्धे अतो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपत्सर्वाः अस्मादितो मुतः अग्निर्वायु च सूर्यश्च सहजन्तस्करद्धिया इति वायुवश्वारश्मिपतयः लोकं प्रणछिद्रं प्रण यास्तित्रप्रमजाः इन्द्रघोषा वो वर्षभिरेवाह्येवेति पंचचितय उपददाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणीय द्वितीया उपददाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतिष्ठति एतमग्निञ्चिनुते यौचैनमेवं वेद अग्निं प्रणीयोपसमादाय तमभित एता अभिष्टका उपददाति अग्निहोत्रिदर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अतो आहुः सर्वेषु यज्ञकृतिष्विति
अतः स्महारुणस्वायम्भुवः सावित्र सर्वोऽग्निरित्यननुषङ्गं मन्यामहे नानावा एतेषां वीर्याणि कमग्निञ्चुनुते क्षत्रियमग्निञ्चिन्वाणः कमग्निञ्चुनुते सावित्रमग्निञ्चिन्वाणः कमग्निञ्चुनुते नाचिकेतमग्निञ्चिन्वाणः कमग्निञ्चुनुते चातुर्होत्रियमग्निञ्चिन्वाणः कमग्निञ्चुनुते वैश्वतमग्निञ्चिन्वाणः कमग्निञ्चुनुते उपानुवाक्यमाशुमग्निञ्चिन्वाणः कमग्निञ्चुनुते इममारुणकेतुकमग्निञ्चिन्वाण इति वृषा वा अग्निः वृषाणो सग्स्पालयेत् अन्येतासेज्ञः तस्मान्नानुषज्जः सोत्तरवेदिषु कृतुषु चिन्विता उत्तरवेद्याहुः अग्निचीयतेः प्रजाकामश्चिन्विता प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजावाहन् भवति एवं वेद पशुकामश्चिन्विता संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चुनुते पशुमान् भवति एवं वेद वृष्टिकामश्चिन्विता आपो विवृष्टिः पर्जन्यो वर्षको भवति एवं वेद आमयावी चिन्विता आपो वे भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभितमग्निश्चिन्विता वज्रो वा आपः वज्रमेव भ्रातुर्ये प्रहरति शृणुतयेनं तेजस्कामो यशस्कामः ब्रह्मवच्चसकाम स्वर्गकामश्चिन्विता एतावद्भावास्ति यावदेवास्ति तदवरुन्धे तस्यैतद्वृतं वर्षतिनतावेत् अमृतं वा आपः अमृतत्यानन्तरित्यै नाप्सुमूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरणतिदाहाय न पुष्करपर्णानि हिरण्यं वा दितिष्ठेत् एतस्याग्नेरणभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्य घातुकायेन मोदकानि भवन्ति अघातुका आपः एतमग्निञ्चुनुते यौचेनमेवं वेद इमानुकं भुवनाशीषदेमा इन्द्रस्य विश्वे देवाः यज्ञञ्चनस्तन्मन्तप्रदाञ्च आदित्यैरिन्द्रसहशीषदातु आदित्यैरिन्द्रसगणो मरुद्भिः अस्माकं भूत्पपिता तनूनाम् आप्लवस्व आण्डीवजामुहुः शुकादीन् दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायम्भुवाः ये शरीराण्यकल्पयन् ते देहं कल्पयन्तु मार्चते क्यास्मतीरिषत् उत्तिष्ठतमा सप्त अग्निमिच्छत्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सैजोषसः युवासुवासाः अष्टाचक्राणवद्वारा देवानां पूरयोध्या तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैताहं ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुकीर्तिं प्रदां ददुः विभ्राजमानानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मा विवेशा पराजिता पराङ्येत्यज्ञामयी पराङ्येत्यनाशकी इह चामुत्र चान्वेति विश्वान् देवासुरान् भयान् यत्कुमारी मन्त्रयते यज्ञोषित्यप्रतिव्रताः अरिष्टय्यत्किञ्च क्रियते अग्निश्च तनुवेदति अच्युता सच्युताश्च यज्वानो येऽप्य यज्वनः स्वर्यन्ते नाप्येक्षन्ते इन्द्रमग्निञ्च ये विदुः शिखता इव संयन्ति रश्मिभिः समुदीरिताः अस्मान् लोकादमुष्माश्च ऋषिभिरदात् कृष्णिभिः अपेतवीतविशतपतातः ये तस्तपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्मोदानमस्मै निमुनन्द्रनुभात्वर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारुणीषु च ये हिताः रेतः पीता आण्डपीताः अङ्गारेषु च हे हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभं पृतनाञ्च यमस्य च वरुणस्याश्विनो रग्नेः मरुताहाञ्च विहायसां कामप्रेमणं मे अस्तु सख्ये वास्मि सनातनः इति नाको ब्रह्मीश्वरो रो या रोदनं पुत्राणोपो देवी रिहायिता विशीष्णीं गृद्धशीष्णीं च अपेतो निरृतिं मतः परिपादग्श्वेतकुक्षं निजङ्गगुं शबलोदरं सतान् वाचायाय सह अग्नेनाशय सन्दृशः
ईशासूये बुभुक्षां मन्युं कृत्यां च दीदिरे रतेन किगुं शुकावता अग्नेनाशय सन्दृशः पर्जन्याय प्रगायत दिविस्पुत्राय मीडुषेः सनो यमसमिच्छतु इदं वच पर्जन्याय स्वराजेः श्रुतो अश्वन्तरं तद्दियोत मयो भूर्त्वातो विश्वकृष्टयः सन्तस्मै विप्पला ओषधी देवगोपाः यो गर्भमोषधीनां गवाहां कृणोत्यर्वतां पर्जन्यपुरुषीणां पुनर्मामैन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमैतुमा पुनर्द्रविणमैतुमा यन्मेद्यरेत पृथिवीमस्कान् यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुर्वाय वर्तते यन्मेरेत प्रशिष्यते यन्म आजायते पुनः तेन मामूर्तं कुरु तेन सुप्रजसं कुरु अद्यशिरोधा जायत तव वै श्रवणः सदा तिरोदेहि सपत्नानः ये अपोक्ष्णन्ति केचनः त्वाष्णीं मायां वैहि श्रवणः रतगुं सहस्रवन्दुरं पुरुषर्तगुं सहस्राश्वम् आस्तायाहिनो बलिं यस्मै भूतानि बलिमा वहन्ति धनङ्गावो अस्ति हिरण्यमश्वान् असामसुमतौ यज्ञस्य श्रियं विव्रतो नमुकीं विराजं सुदर्शने च क्रौञ्चे च मैनागे च महागिरौ सतत्वाटारगमन्ता सगुंहार्यन्नगरन्तव इति मन्त्राः कल्पोत ऊर्ध्वम् इति बलिगुंहरेत् हिरण्यनाभये विद्युते कौबेरायायं बलिः सर्वभूताधिपतये नमैति अथ बलिगुंहृत्वोपतिष्ठेत शत्रं शत्रं वैहि श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु माहिगुंसीः अस्मात् प्रविश्यानमद्दीति अत तमग्निमादधीत यस्मिन्नेतत् कर्म प्रयुञ्जीत तिरोधाभूः तिरोधाभुवः तिरोधास्वः तिरोधाभूर्भुवस्वः सर्वेषां लोकानामाधिपत्ये सीदेति अत तमग्निमादधीत यस्मिन्नेतत् कर्म प्रयुञ्जीत तिरोधाभूः स्वाहा तिरोधाभुवः स्वाहा तिरोधास्वः स्वाहा तिरोधाभूर्भुवस्वः स्वाहा यस्मिन्यस्य काले सर्वा आहुतिहुता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नन्नकाले प्रयुञ्जीत परशुत्यजनाद्वेपि मास्मप्रमाद्यन्तमाद्वापयेत् सर्वार्थाः सिद्ध्यन्ते एवं वेद शुद्ध्यन्निदमजानतां सर्वार्था न सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदयेशतः तस्मा इममग्रविण्डं जुहोमि यस्मै समेर्तान्मा विवदीत् मयि स्वाहा राजाधिराजाय प्रसक्यशाहिनेः नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणाशश्च ऋषयो वातरशनाः प्रतिष्ठागं सदा हि समाहितासो सदायतं शिवानः शन्तमा भवन्तु दिव्या आपोषदयः स्मृणीका सरस्वती मा देव्योमसन्दृशी संवत्सरमेतत्प्रजञ्चरेत् द्वौ नियमस्समासेन तस्मिन् नियमविशेषाः त्रिशिबिनमुदगोपस्पर्शि चतुर्थकालबाणभक्तः स्यात् अहर्हर्वा वैषमश्नीयात् औदुम्बरीभिः समग्निं परिचरेत् पुनर्मामैविन्द्रियमित्येतेनानुवाक्येन उद्धृतपरिभूताभिरभिक्खार्यं कुर्वीत असंशयवान् अग्नेयवायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्य त्रिशुभ्य संवत्सराय वरुणाय अरुणाय तीव्रतहोमाः प्रवर्ग्यवदादेशः अरुणाकाहाण्डर्षयः अरण्येति ईरन् भद्रङ्कर्णे विरितिद्वे च भित्वा महानाम्नि
भीरुतदगुं सग्स्पर्श तमाचाहार्यो दद्यात् शिवानशन्तमेत्योषधीरा लभते श्रीडिङ्केति भूमिम् एवमपवर्गे धेनुर्दक्षिणा किगुं संवासक्षोमम् अन्यत्वा शुक्लं यथाशक्ति वा ये वग्स्वाध्यायधर्मेण अरण्येति ईत तपस्वी पुण्यो भवति। ओम श्री छाया सुवर्चलांबा समेत श्री सूर्यनारायण स्वामिने नमः। ओम नमो नारायणाय। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुभागं दस्सनोभिः वशेम देवैतं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नत्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ददातु। ओम शांति शांति शांति। हरि ओम।